द्वितीय स्कंदः अथ अष्टमोऽध्यायः 8th chapter from श्लोका 16 प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः महतां चानुचरितं वर्णाश्रमविनिश्चयः मगधां चानुचरितं वर्णाश्रमविनिश्चयः मगधां चानुचरितं वर्णाश्रमविनिश्चयः प्रमाणमण्डकोशस्य वाक्याभ्यन्तरभेदतः मगधां चानुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यतमं हरेः ऋणां साधारणो धत्तः सविशेषश्च यादृशः दृढां साधारणो धर्मः सविशेषश्च यादृशः दृढां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् श्रेणीतां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् श्रेणीतां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् दृढां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् तत्त्वानापरिसङ्ख्यानं लक्षणं हेतुलक्षणम् पुरुषाराधनविधिः योगस्याध्यात्मिकस्य च योगेश्वरीश्वर्यगतिः लिङ्गभङ्गस्तु योगिनाम् योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनाम् योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनाम् वेदोपवेदधर्माणाम् इतिहासपुराणयोः वेदोपवेदधर्माणाम् इतिहासपुराणयोः वेदोपवेदधर्माणाम् इतिहासपुराणयोः योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनाम् वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः
इष्टावोर्गस्य काम्यानां त्रिवर्गस्य च या विधिः इष्टावोर्गस्य काम्यानां त्रिवर्गस्य च या विधिः सम्भवः सर्वभूतानां विक्रमः प्रतिपक्रमः इष्टावोर्गस्य काम्यानां त्रिवर्गस्य च या विधिः यश्चानुशायिनां सर्गः पाखण्डस्य च सम्भवः यश्चानुशायिनां सर्गः पाखण्डस्य च सम्भवः यस्यानुशायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनः बन्धमोक्षौ च व्यवस्थानं स्वरूपतः आत्मनः बन्धमोक्षौ च व्यवस्थानं स्वरूपतः आत्मनः बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यस्यानुशायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभुः सर्वमेतच्च भगवन् पृच्छते मेनु पूर्वशः सर्वमेतश्च भगवन् पृच्छते मेनु पूर्वशः सर्वमेतश्च भगवन् पृच्छते मेनु पूर्वशः सर्वमेतच्च इशिल्लै सर्वमेतच्च भगवन् पृच्छते मेनु पूर्वशः सर्वमेतश्च भगवन् पृच्छते मेनु पूर्वशः सर्वमेतश्च भगवन् पृच्छते मेनु पूर्वशः तत्त्वतोऽर्हसि उदाहर्तुम् प्रपन्नाय महामुने तत्त्वतोरस्तुहार्तुम् तत्त्वतोऽर्हस्युदाहर्तुम् तत्त्वतोरस्युदाहर्तुम् प्रपन्नाय महामुने तत्त्वतोरस्युदाहर्तुम् प्रपन्नाय महामुने सर्वमेतश्च भगवन् पृच्छते मेनु पूर्वशः तत्त्वतोरस्युदाहर्तुम् प्रपन्नाय महामुने अत्र प्रमाणं हि भवान् परमेष्टि यथात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतम् न मे सवः परायन्ति अशनादमी न मे सवः परायन्ति ब्रह्मन् अनशनादमी
ब्रह्मन् ब्रह्मन् अनशनादपि न मे समपरायन्ति ब्रह्मन् अनशनादपि पिबतः अच्युत पीयूषम् अन्यत्र कुपिता द्विजात् बिबदः अच्युत पीयूषम् अन्यत्र कुपितात् द्विजात् विपदः अच्युत पीयूषम् अन्यत्र कुपितात् द्विजात् न मे समपरायन्ति ब्रह्मण्यनशनादपि बिभेदः अच्युत पिबदः अच्युत पीयूषम् पिबदः अच्युत पीयूषम् अन्यत्र कुपितात् द्विजात् सूत उवाच सुत उवाच सुत उवाच सौपामन्त्रितो राज्ञा कथायामिति सत्पतेः उपामन्त्रितो राज्ञा कथयामिति सत्पतेः सौपामन्त्रितो राज्ञा कथयामिति सत्पतेः कथायाम् इति सत्पतेः कथयामिति सत्पतेः ब्रह्मरातो वृषं प्रीतः विष्णुरातेन संसदि ब्रह्मरातो प्रसम्पेतः विष्णुरातेन संसदि ब्रह्मरातो प्रसम्पेतः विष्णुरातेन संसदि सूत उवाच सौपामन्त्रितो राज्ञा कथयामिति सत्पतेः कथयामिति सत्पतेः ब्रह्मरातो प्रसम्पेतः विष्णुरातेन संसदि प्राह भागवतं नाम पुराणं ब्रह्म संहितम् प्रागभागवतं नाम पुराणं ब्रह्म संहितं प्रागभागवतं नाम पुराणं ब्रह्म संहितं ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते प्रागभागवतं नाम भागवतं नाम प्रागभागवतं नाम पुराणं ब्रह्म संहितं ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते यद्यत् परीक्षित ऋषभः पाण्डूनाम् अनुपृच्छति आनुपूर्व्येन तत्सर्वम् आख्यातुमुपचक्रमे आनुपूर्व्येन